अनम्यूट योर माइक, भवान् जानाति खलु कथम् अन्म्यूट् करणीयम्। अन्म्यूट्, हा, आरम्भं करोतु। सुप्रभातं वज्रयुध्मा। सुप्रभातम् आचार्य। भवान् कः अत्र, चन्द्रशेखरः कस्य वचनं वदति? अब्बा, हा, आरम्भं करोतु, पश्यामः आजाद् चन्द्रशेखरः किं वदति। चन्द्रशेखरः हा स्वातन्त्र्याय क्रान्तिं कृतवान्। हा चन्द्रशेखरः लोक आजादिति नाम्ना लोकप्रियः आसीत्। चन्द्रशेखरस्य पितुः नाम पण्डित सीताराम तिवारी। चन्द्रशेखरस्य अम्बायाः नाम जङ्गराणी देवी। अनन्तरं जर्जः पृष्टवान् तव नाम किं, तव पितुः नाम किं, तव नाम किं, तव पितुः नाम किं, त्वं कुतः आगतवान् इति। अनन्तरं स उक्तवान् तस्य नाम आसाद् इति, तस्य पितुः नाम आजादी इति, सः कारागृहात् आगतवान्। तदनन्तरं ब्रिटिश् जनाः तं मार्जितुम् आगतवान्। अतः तदा सः स्वयं मृतवान्। धन्यवादः वज्रयुध्मा, बहु सुन्दरं, सम्यक् आसीत्। इदानीं